भगवद गीता सेकेंड चैप्टर द्वितीयोध्याय। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्री भगवान उवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनाद्यजुष्ट मसज्ञ मकीर्तिकरमर्जुन क्वैव्यङ्गमास्मगमप्रार्थ्य नैतच्चज्जु पपद्यते क्षुद्रं हृदय गौर्बल्यं तप्तोत्तिष्ठ परन्तप। अर्जुनवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतिजस्यामि पूजार्हा परिसूदन। गुरून् हत्या हि महानुभावान् श्रेयो भक्तुं भोक्ष्यामपीह लोके हत्यार्थकामां सुगुरून्निहैव भुञ्जीय भोगान् रुधिरप्रदिघ्यान् न चैतविद्मां कतरन्नो गरीयो यद्वा जयिमा यदि वा न जयेयु यानेव हत्या न जिजीविषामः सेव स्थिताः कर्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्म संगमोरचेतः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधीमां त्वां प्रपन्यम् नहि प्रपश्यामि मम पुनद्य यच्छोकमुच्छोषणमिन्द्रियाणाम् वापभूमावसपत्नमिध्यं रज्जं श्रवणमपि चाधिपत्यम्। संजय उवाच एवमुक्ता ऋषिकेशं गुराकेश परन्तपः न जुष्ट इति गोविन्द मुक्त्या तुष्णीं बभूव। तमुवाच ऋषिकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः। श्री भगवान उवाच अशुच्यान्नशोचस्तं प्रज्ञावादां सभात् गतासु न गतासु निश्चलानुशोचन्ति पंडिताः नत्तीवाहं जातुनाथं नत्तं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयं मतः परम्। दीनस्मिन् यथा देहि कौमारयौवनं जरा तथा देहान्तरं प्राप्ति धीरस्तत्र नयति। मात्रा स्पर्शात् कौन्तेय शीतोष्ण सुखदुःखदाः आगमापायिनो नित्यास्तां स्थितिक्षश भारत। यं हि न बध्यन्ते ते पुरुषं पुरुषर्षभा समादुःखसुखं धीरं सोमृतत्ताय कल्पते। नासतो विद्यते भाव न भावो विद्यते सतः उभयोरपि तिष्ठन्त्य तनयोस्तत्तदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततम् विनाशमभ्यस्यात् न कश्चित् कर्तुमर्हति। अन्तमन्त इमे देहा नित्यसूक्ता शरीरिणां
अनासीन प्रमेयस्य तस्मात् युद्धस्य भारत जैनं व्यक्तिहन्त्यानं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचि नायं वृत्त्या भवितावानुभूयम् अजो नित्य शाश्वतोऽयं पुराणो न हन्यते अन्नवाणी शरीरे वेदाविनाशिनं नित्यं यैनम् अजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम् पाशांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्ण्या नन्यानि संयाति नवानि देहि नैनं छिन्नन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लीरन्त्याप न शोषयति मारुतः अच्छिद्योऽयं दाह्योऽयम् अक्लिद्यो अशोष एव च नित्यः सर्वगतः स्वानो रसूलोऽयं सनातनः अव्यक्तं मयमचिन्तु मया विकार्यमयमुच्यते तस्मादेवं विदितैनं नानुशोचितुमर्हसि अदच्चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि तं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यार्थी न तं शोचितुमर्हसि अव्यक्त्यादीनि भूतानि वक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र क्या परिवेदना आश्चर्यत् पश्यति कश्चिदेनं आश्चर्यवत् वदति तथैव चान्यम् आश्चर्यवच्चैनं मन्यः शृणोति श्रुत्वाप्येनं वेदन चैव कश्चित् देहि नित्यमबद्धोऽयं देहि सर्वस्य भारत तस्मात् सर्वाणि भूतानि न तं शोचितुमर्हसि सधर्ममपि चावेक्ष्य न विकाम्पितुमर्हसि धर्माद्धिजुध्याच्छेय अन्यः क्षत्रियस्य न विद्यते यदिच्छया सोपपन्नं सर्वदारमपावृतं सुखिनः क्षत्रियाः प्रार्थौ लभन्ते युद्धमीदृशम् अथ चेत्तामिमं धर्मं संग्रामं न करिष्यसि ततः सधर्मं कीर्तिं च विद्या पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते वयम् संभावितस्य च कीर्ति मरणादतिरिच्यते भयादरणाद् परतं मंशन्ति तां महारथां जीसां च तं बहुमतो भूत्यायास्यति लाघवम् वाच्यवादांश्च बहुं वदिष्यन्ति दबाहितां निन्दन्त्यस्तव सामर्थ्यं सुतो दुःखतरं न किम् अतो वा प्राप्स्यसि सत्यं जित्या वा भोक्ष्यसि महीं तस्मात्तिष्ठ कौन्तेय युद्धाय कृतनिश्चय सुख दुःखे समे कृत्या लाभालाभौ जयाजयौ
ततुबुद्धाय युद्धस्य नैवं पापमवाप्स्यसि ईशा ते अविदा सांख्ये बुद्धियोगे इति मां शृणु बुद्ध्या युक्तो यथा प्राच कर्मबन्धं प्रहास्यसि नियाभिक्रमणाशोस्ति प्रत्यवायो न विद्यति स्वल्पमप्यस्य धर्मस्य त्रयति महतो भयात् नमसात्मिका बुद्धिरेकेह कुरुनन्दन बहुशाखा जनन्त्याश्च बुद्धयो भवशायिनाम् जामिमां पुष्पितां वाचं प्रवदन्त्यभ्युपस्थिताः वेदवादरता प्रार्थ्य नन्नदस्तीति बाधिनः कामात्मनः सद्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैषज्जगतिं प्रति भोगैषज्यप्रधक्त्यानां तयापहितचेतसाम् भवसात्मिका बुद्धि समाधो न विधीयते त्रैगण्यविषया वेदा निःश्रीगण्या भवार्जुना निर्धन्ना नित्यसत्तस्थो निर्योगाक्षेमयात्मान् जावानर्थयुधोपानि सर्वतो संकृतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फलहेतुभ्यो मा ते संगस्तकर्मणि योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्धो सिद्धयो समो भूत्वा समत्तं योग उच्यते दूरेण च कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्य कृपणाफलहेतवः बुद्धियुक्तो जहातीह युगेषु कृतदुष्कृते तस्माद् योगाय युद्धस्य योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनोन्मुक्त्या पदं गच्छन्तनामयम् यदा ते मोकलिलं बुद्धिप्रतिधरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य सुतस्य च श्रुतिभिः प्रतिविन्याते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुनवाच स्थित प्रकृष्ट का भाषा समाधि सस्य केशव स्थितहि किं प्रभासीत किमासीत ब्रजीत। श्री भगवान वाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोरथ गतान् आत्मन्नेव आत्मना तुष्ट स्थित प्रकृतिरुच्यते। दुःखेशनुद्विग्नमना सुखेषु विगतस्पृहा वितराग भय क्रोध स्थितधि मुनिरुच्यते। ज सर्वत्र न विस्नेह तत्तत्प्रयापशुहा शुभं नाभिनन्दन्ति नादिष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कुर्मन्नान्निव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ति निराहारस्य देहिनां रसोवर्जं रसोपस्य परं दृष्ट्या निवर्तते। यततोऽध्यपिकान्तिय पुरुषस्य विपस्थिता इन्द्रियाणि प्रमाथानि हरन्ति प्रसभं मनः। त्वानि सर्वाणि संयम्य युक्तयासीत मत्परः वसे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषाणपुंस संगस्तेषु उपजायते
संगात् संजायते काम, कामात् क्रोधा विजायते, क्रोधाद् भवति संगमोह, संगमोहात् स्मृतिविभ्रमः, स्मृति भ्रंशात् बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति, रागोद्देशवियुक्तैस्तु विषयानिन्द्रियैश्चरन्, आत्मवश्यै विधेयात्मा प्रसादम् अधिगच्छति, प्रसादे सर्वदुःखानां हानिरसोपजायते, प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते, नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना, न चाभावत शांति रसान्तस्य कुतः सुखम्, इन्द्रियाणां हि चरतां जन्मनो नो विधीयते, तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि, तस्माद् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता, जानीसा सर्वभूतानां तस्यां जागृति जागृति संयमी, यस्यां जागृति भूतानि सा निशा पश्यतो मुनिः, आपूर्यमानम् अचलप्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत्, तदवत् कामायं प्रविशन्ति सर्वे, स शान्तिमाप्नोति न कामकामी, विहाय कामान्य सर्वान् पुमांश्चरति निःस्पृहः, निर्ममो निरहंकारः स शान्तिमधिगच्छति।